देवी भागवतं 7th स्कन्दं 32nd chapter. देवी उवाच शृण्वन्तो निर्जराः सर्वे व्याहरन्त्यावचो मम यस्य श्रवणमात्रेण मद्रूपत्वं प्रपद्यते अहमेव आस पूर्वन्तो न अन्यत् किञ्चित् नगाधिप तदा आत्मरूपं चित् संवित् परब्रह्म एकनामकम् अप्रतर्क्यम् अनिर्देश्यम् अनौपम्यम् अनामयं तस्य कच्चित् स्वतः सिद्धा शक्तिः माया इति विश्रुता न सती सा न असती सा न उभयात्मा विरोधतः एतद्विलक्षणा काचित् वस्तुभूता अस्ति सर्वथा पावकस्य उष्णता इव इयम् उष्ण अंशोः इव दीदितिः चन्द्रस्य चन्द्रिका इव इयं मम इयं सहजा ध्रुवा तस्यां कर्माणि जीवानां जीवाकालाश्च संचरे अभेदेन विलीना स्युः सुषुप्तौ व्यवहारवत् स्वशक्तेश्च समायोगात् अहं बीज आत्मतां गता स्व आधार आवरणात् तस्याः दोषत्वं च सम् आगतं चैतन्यस्य समायोगात् निमित्तत्वं च कथ्यते प्रपञ्च परिणामाच्च समवायित्वम् उच्यते केचित् तां तप इत्याहुः तमः केचित् जडं परे ज्ञानं मायां प्रदानं च प्रकृतिं शक्तिम् अपि अजां विमर्श इति तां प्राहुः शैवशास्त्रविशारदाः अविद्याम् इतरे प्राहुः वेदतत्त्वार्थचिन्तकाः एवं नानाविधानि स्युः नामानि निगमादिषु तस्याः जडत्वं दृश्यत्वात् ज्ञाननाशात् ततः असति चैतन्यस्य न दृश्यत्वं दृश्यत्वे जडमेव तत् स्वप्रकाशं च चैतन्यं न परेण प्रकाशितम् अनवस्थादोषसत्वात् न स्वेन अपि प्रकाशितं कर्मकर्तृविरोधः स्यात् तस्मात् तद्दीपवत् स्वयं प्रकाशमानम् अन्येषां भासकं विद्धि पर्वत अत एव च नित्यत्वं सिद्धसंवित् तनोः मम जाग्रस्वप्न सुषुप्त्यादौ दृश्यस्य व्यभिचारतः संविदः व्यभिचारश्च न अनुभूतः अस्ति कर्हिचित् यदि तस्य अपि अनुभवः तर्हि अयं येन साक्षिणा अनुभूतः स एव अत्र शिष्टः संवित् वपुः पुरा अत एव च नित्यत्वं प्रोक्तं सत् शास्त्रकोविदैः आनन्दरूपता च अस्याः परप्रेमास्पदत्वतः मानभुवं हि भूयासम् इति प्रेमात्मनि स्थितं सर्वस्य अन्यस्य मिथ्यात्वात् असङ्गत्वं स्फुटं मम अपरिच्छिन्नता अपि एवं अत एव मता मम तच्च ज्ञानं न आत्मधर्मः धर्मत्वे जडता आत्मनः ज्ञानस्य जडशेषत्वं न दृष्टं न च सम्भवी चित् धर्मत्वं तथा नास्ति चितः चित् न हि भिद्यते तस्मात् आत्मा ज्ञानरूपः सुखरूपश्च सर्वदा सत्यः पूर्णो अपि असङ्गश्च द्वैतजालविवर्जितः स पुनः कामकर्मादियुक्तया स्वीय मायया पूर्व अनुभूत संस्कारात् कालकर्मविपाकतः अविवेकाच्च तत्त्वस्य सिसृक्षावान् प्रजायते अबुद्धिपूर्वः सर्गः अयं कथितः ते नगाधिप एतद्धि यन्मया प्रोक्तं मम रूपम् अलौकिकम् अव्याकृतं तदव्यक्तं माया शबलम् इत्यपि प्रोच्यते सर्वशास्त्रेषु सर्वकारणकारकं तत्त्वानामादिभूतं च सच्चिदानन्दविग्रहं सर्वकर्म घनीभूतं इच्छाज्ञानक्रियाश्रयं ह्रीकारमन्त्रवाच्यं तदा आदितत्त्वं तदुच्यते तस्मात् आकाश उत्पन्नः शब्दतन्मात्ररूपकः भवेत् स्पर्शात्मकः वायुः तेजो रूपात्मकं पुनः जलं रसात्मकं पश्चात् ततो गन्धात्मिकाधरा शब्द एकगुण आकाशः वायुः स्पर्श रव अन्वितः शब्दस्पर्शरूपगुणं तेजः इति उच्यते बुधैः शब्दस्पर्शरूपरसैः आपः वेदगुणाः स्मृताः शब्दस्पर्शरूपरसगन्धैः पञ्चगुणाधरा तेभ्यः अभवत् महत् सूत्रं यल्लिङ्गं परिचच्यते
सर्वात्मकं तत् सम्प्रोक्तं सूक्ष्मदेहः अयम् आत्मनः अव्यक्तं कारणो देहः स च उक्तः पूर्वमेव हि यस्मिन् जगद्बीजरूपं स्थितं लिङ्ग उद्भवः यतः ततः स्थूलानि भूतानि पञ्चीकरणमार्गतः पञ्चसङ्ख्यानि जायन्ते तत्प्रकारस्तु अथ उच्यते पूर्व उक्तानि च भूतानि प्रत्येकं विभजेत द्विधा एकं भागम् एकस्य चतुर्धा विभजेत् किरे स्व इतर द्वितीयांशे योजनात् पञ्चते तत्कार्यं च विराट् देहः स्थूलदेहः अयमात्मनः पञ्चभूतस्थसत्त्वांशैः श्रोत्रादीनां समुद्भवः ज्ञानेन्द्रियाणां राजेन्द्र प्रत्येकं मिलितैः तु तैः अन्तःकरणमेकं स्यात् वृत्तिभेदात् चतुर्विधं यदा तु सङ्कल्पविकल्पकृत्यं तदा भवेत् तन्मनः इति अभिख्यं स्याद्बुद्धिसज्ञं च यदा प्रवेत्ति सुनिश्चितं संशयहीनरूपम् अनुसन्धानरूपं तत् चित्तं च परिकीर्तितम् अहंकृति आत्मवृत्त्या तु तद् अहंकारतां गतं तेषां रज अंश जातानि क्रमात् कर्मेन्द्रियाणि च प्रत्येकं मिलितैः तैः तु प्राणः भवति पञ्चधा हृदि प्राणः गुदे अपानः नाभिस्तस्तु समानकः कण्ठदेशे अपि उदानः स्यात् ध्यानः सर्वशरीरगः ज्ञानेन्द्रियाणि पञ्च एव पञ्चकर्मेन्द्रियाणि च प्राणादिपञ्चकं चैव धिया च सहितं मनः एतत् सूक्ष्मं शरीरं स्यात् मम लिङ्गं तद् यदुच्यते तत्र या प्रकृतिः प्रोक्ता सा राजन् द्विधा स्मृता सत्त्वात्मिका तु माया स्यात् अविद्या गुणमिश्रिता स्व आश्रयं या तु संरक्षेत् सा माया इति निगद्यते तस्यां यत्प्रतिबिम्बं स्यात् बिम्बभूतस्य च ईशितुः स ईश्वरः सम् आख्यातः स्व आश्रय ज्ञानवान् परः सर्वज्ञः सर्वकर्ता च सर्व अनुग्रहकारकः अविद्यायां तु यत्किञ्चित् प्रतिबिम्बं नगाधिप तदेव जीवसज्ञं स्यात् सर्वदुःखाश्रयं पुनः द्वयोः अपि इह सम्प्रोक्तं देहत्रयम् अविद्यया देहत्रय अभिमानाच्च अपि अभूत् नामत्रयं पुनः प्रज्ञास्तु कारणात्मा स्यात् सूक्ष्मदेही तु तैजसः स्थूलदेही तु विश्वाख्यः त्रिविधः परिकीर्तितः एवमीशः अपि सम्प्रोक्तः ईशसूत्रविराट्पदैः प्रथमः व्यष्टिरूपस्थो समष्टि आत्मा परस्मृतः स हि सर्वेश्वरः साक्षात् जीव अनुग्रहकाम्यया करोति विविधं विश्वं नानाभोग आश्रयं पुनः मच्छक्तिः शक्तिप्रेरितः नित्यं मयि राजन् प्रकल्पितः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां सप्तमस्कन्धे देवी गीतायां देव्या व्यष्टिसमष्टिरूपवर्णनं नाम 32 सर्वं जगदम्बार्पणमस्तु।